संस्कृतसम्भाषणकक्षायां भवतां सर्वेषां हार्दिकं स्वागतम्। ध्येयमन्त्रेण प्रारम्भं कुर्मः। अहम् एकां पङ्क्तिं वदामि, भवन्तः अनुवदन्तु। पठामि संस्कृतं नित्यम्। पठामि संस्कृतं वदामि संस्कृतं सदा। वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक्। ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम् संस्कृतस्य प्रचाराय प्रसाराय नैजं सर्वं ददाम्यहम्। नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम् श्रेया घोषालः गायिका अस्ति। श्रेया घोषालः गायिका अस्ति। माधुरी दीक्षितः नायिका अस्ति। माधुरी दीक्षितः नायिका अस्ति। अहम् शिक्षिका अस्मि। माधुरी दीक्षितः महिला अस्ति। अहं महिला अस्मि। अहं महिला अस्मि। भवान् शिक्षकः अस्ति। अहं शिक्षकः अस्मि। भवती अध्यापिका अस्ति।
अस्ति अहम् अध्यापिका अस्मि। अनिरुद्ध महोदय। नंबर 3 भवान् पुरुषः अस्ति अनन्तरम् अहं पुरुषः अस्मि। समीचीनं। नंबर 4 सः सज्जनः अस्ति। अहं सज्जनः अस्मि। उत्तमम्। रिङ्कु महोदय। रिङ्कु महोदय भवती वदतु। सा छात्रा अस्ति अहं छात्रा अस्मि। सम्यक्। द्युति दत्ता महोदय। एषा प्रतिवेशिनी अस्ति अहं प्रतिवेशिनी अस्मि। सम्यक्। प्रियंका सिंह। हाँ मैम for it मैम नंबर 5 सा छात्रा अस्ति सा छात्रा नंबर 6 सा छात्रा अस्ति अहं छात्री अस्मि। छात्री न छात्री शब्दस्य अर्थः छात्रस्य पत्नी। छात्री महिला छात्रा किन्तु छात्री शब्दस्य अर्थः छात्रस्य पत्नी छात्री। मम भाषायां वयं छात्री इति वदामः, संस्कृतेन छात्रा। शुभम रॉय नंबर 7 एषः नायकः अस्ति अहं नायकः अस्मि। समीचीनं। शर्मिला घोष महोदय। हाँ मैम सा सुन्दरी अस्ति अहं सुन्दरी अस्मि। सम्यक्। नंबर 9 कः वदति? अनिरुद्ध महोदय। आं महोदय। वदतु। सः सैनिकः अस्ति अहं सैनिकः अस्मि। सम्यक्। नंबर 10 का वदति? अहं वदामि। अवश्यं वदतु। सा जननी अस्ति अहं जननी अस्मि। सम्यक्। इदानीम् अस्ति अस्मि द्वारा वाक्यं रचनीयं। छात्रः अध्यापकः, सः छात्रः अस्ति अहम् अध्यापकः अस्मि। एवं ईशिता मण्डल महोदय वदतु। न श्रूयते, शोना যাচ্ছে না, কি বলছেন? হরি ওম। বাকিরা কি শুনতে পাচ্ছেন? ना मैम। तर्हि भवत्याः एव नेट्वर्क् समस्या स्यात्। अन्य कापि वदतु। नंबर 1 छात्रः अध्यापकः। अहं वदामि। सुस्मिता करण महोदय वदतु। सः छात्रः अस्ति अहम् अध्यापिका अस्मि। अहम् अध्यापिका अस्मि। सम्यक्। अनन्तरं वदतु। का वदति? अहं वदामि। सुपर्णा महोदय वदतु। सा माता अस्ति अहं पुत्री अस्मि। सम्यक्। सः दुष्ट अस्ति अहं सज्जन अस्मि। सम्यक्। अनन्तरं वदतु।
अहं वदामि। अहं वदामि। अवश्यम्। सा सा अध्यापिका अस्ति। अध्यापिका अस्ति। अहं छात्रा अस्मि। सम्यक्। अनन्तरं प्रत्येकं जनः त्रयं त्रयं वदन्तु। वाक्यत्रयं कः वदति पूर्वं वदतु। पाचकः अस्ति अहं पाचिका अस्मि अनन्तरं अहं वदामि वा? अनिरुद्ध चक्रवर्ती महोदय वदतु। रामः चोरः अस्ति अहम् आरक्षकः अस्मि। सा नायिका अस्ति अहं नायकः अस्मि। उत्तमम्। एषः आपचारकः अहम् आपचारकः उपचारिका उपचारिका वदतु। अहम् उपचारिका अस्मि सा उपचारकः अस्मि सा उपचारिका अस्ति। पुनः एकवारं वदतु अनिरुद्ध महोदय। नंबर 8 पुनः एकवारं वदतु। अहम् उपचारकः अस्मि सा उपचारिका अस्ति। साधु सम्यक्। महोदय अहं वदामि वा? शुभम रॉय। अनन्तरं प्रियंका सिंहजी। सः स्वामीजी अस्ति अहं वैज्ञानिकः अस्मि। सम्यक्। सः जननी अस्ति अहं पुत्रः अस्मि। सः जननी अस्ति न सा। साह जननी। हाँ मैडम साई बोलेছি बड़टा। सा जननी अस्ति अहं पुत्र अस्मि। सम्यक् साधु। प्रियंका सिंह महोदय। अहं भगिनी अस्मि। सा भ्राता अस्ति। अहं भूललो। वदतु अनन्तरम्। अहं पुत्री अस्मि। सा माता अस्ति। मैम এটা কি সৌচিক? কোন नंबर 1 सौचिका। टेलर सौचिकः यः शौचिकः शौचिकायाः और पाশেরটা स्वर्णकारः स्वर्णकार शौचिका अस्ति। ईश स्वर्णकार अस्ति। सः शौचिकः अस्ति। ईश स्वर्णकार अस्ति। सम्यक्। अनन्तरं देवी द्युति दत्ताजी वदतु। अहं भगिनी अस्मि सः भ्राता अस्ति। सः वृक्षः अस्ति अहं वृक्षच्छेदकः अस्मि। सः पुत्रः अस्ति अहं जननी अस्मि। सः स्वामी अस्ति अहं भृत्या अस्मि। सम्यक्। इदानीं भवन्तः स्वयं चिन्तयन्तु। स्वयं विचित्य एकमेकं वाक्यम्। अहं लेखिका अस्मि। अहं सेविका अस्मि। प्रियंका महोदया शिक्षिका अस्ति। रिंकू महोदया गायिका अस्ति। अहं सः
अथवा सा वदन्ति वा? अहं छात्री अस्मि। पुनः एकवारं वदतु, अहं श्रोतुं न शक्नोमि। प्रियङ्का महोदय, अहं দুটোই কি বয়ম মানে অন্য নাকি সদি? सम्यक् न श्रूयते, किञ्चित् उच्चैः वदति वा? ম্যাম এবার শোনা যাচ্ছে? अहं छात्री अस्मि। यात्री। अहं छात्री अस्मि। सः सन्यासी अस्ति। सन्यासी अस्ति, सम्यक्। अपरः कोऽपि? अहं माता अस्मि, सा मम पुत्री अस्ति। इतोपि कः एकमपि वाक्यं न उक्तवान्? तादृशः कोऽपि अस्ति चेत् वदतु। अहं गायिका अस्मि। अहं गायिका अस्मि। सा मम श्रोत्री अस्ति। श्रोता श्रोता अस्ति। कगरी महोदय वदतु। अहं शिक्षिका अस्मि। सा मम छात्रा अस्ति। साधु। व्याघ्रः धावति। व्याघ्रः धावति। मृगः अपि धावति। व्याघ्रः धावति, मृगः अपि धावति। अरिजित् सिंहः किं करोति? गायति। अरिजित् सिंहः गायति। एषः कः अस्ति? सोनू निगमः अपि गायति। कः? सोनू निगमः। वदन्ति वा? सोनू निगम अपि गायति। एषः कः गायति? अरिजित् सिंहः। सोनू निगम। अरिजित् सिंहः गायति, सोनू निगमः गायति। सोनू निगमः गायति, अरिजित् सिंहः अपि गायति। रोटिका अस्ति, ओदनम् अपि अस्ति। अहं रोटिकां खादामि, अहम् ओदनम् अपि खादामि। छात्रः विद्यालयं गच्छति, अध्यापकः अपि विद्यालयं गच्छति। द्वितीयं वाक्यं वने सिंहः वसति, व्याघ्र अपि वसति। अनन्तरं सर्वे मिलित्वा वदन्तु। क्षेत्रे कार्यं करोति, गृहेऽपि कार्यं करोति। गृहे अपि कार्यं करोति। अपि तत्र बलं दातव्यम्। अनन्तरं समाजे सज्जनाः सन्ति, दुर्जनाः अपि सन्ति। अत्र अध्यापकाः सन्ति, अध्यापिकाः अपि सन्ति। शिक्षकः छात्रं पाठयति।
संस्कृतभाषा भाषा प्राचीनभाषा प्राचीनभाषा अस्ति वैज्ञानिकी भाषा अपि वैज्ञानिकी अस्ति। भाषा अपि अस्ति वैज्ञानिकी अपि भाषा अनन्तरं माता अपि पिता अपि अस्ति। समीचीनं। देशे अशान्तिः देशे अस्ति शान्तिः अपि अस्ति शान्तिः अपि अस्ति। शान्तिः अपि अस्ति। समीचीनम्। अहं अहं लेखनी क्रीणामि क्रीणामि वस्त्रम् अपि क्रीणामि। सः बुद्धिमान् अस्ति चतुरः अपि अस्ति चतुरः अपि चतुरः अस्ति। अपि अस्ति। सः चतुरः अपि अस्ति। इदानीं स्वयं वाक्यानि रचयन्ति वा? मम गृहे मम माता अस्ति, पिता अपि अस्ति। अहं छात्रा अस्मि, पुत्री अपि अस्मि। अहम् अपूर्णं वाक्यम्। अहं छात्रा अस्मि, पुत्री अपि अस्मि। उत्तमम्। मन्दिरे शिव अपि दुर्गा माता अस्ति गृहे शिव अपि दुर्गा माता अस्ति पूर्णमेवं वक्तव्यं। गृहे शिवः अस्ति, अनन्तरं किं वक्तव्यं? गृहे शिवः अस्ति अपि दुर्गा माता अस्ति गृहे शिवः अस्ति, दुर्गा माता अपि अस्ति। उत्तमम्। अहं वदतु। कपाटिका अपि अस्ति। गृहे मम गृहे व्यजनम् अस्ति, कपाटिका अपि अस्ति। समीचीनम्। कीटके दुग्धम् अस्ति, जलम् अपि अस्ति। उद्याने मम उद्याने पाटलपुष्पम् अस्ति। मम उद्याने पाटलपुष्पम् अस्ति, कमलपुष्पम् अपि अस्ति। अहम् शाकुन्तलं पठामि, अहं कादम्बरीम् अपि पठामि। एवं भवन्तः किं किम् अपि पठन्ति वदन्ति वा? अहं संस्कृत वर्गं करोमि, जर्मन भाषापि वर्गं करोमि। अहं संस्कृत भाषां पठामि, जर्मन भाषाम् अपि पठामि। मैडम संस्कृत ना संस्कृतम कोनटा হবে? संस्कृत भाषा अथवा केवलं संस्कृतम्। अच्छा, यदि मिलित्वा वदति तर्हि संस्कृत भाषा, नो चेत् केवलं संस्कृतम्। अच्छा। अहं रघुवंशं पठामि, अष्टाध्यायीम् अपि पठामि। समीचीनम्। अहं विष्णुपुराणं वदतु। अहं मेघदूतं पठामि दशकुमारचरितम् अपि पठामि साधु। अहं श्रीमद्भागवत महापुराणं पठामि, शिवपुराणम् अपि पठामि। साधु। इदानीं भवन्तः किं किम् अपि खादन्ति? अहम् ओदनं खादामि, रोटिकाम् अपि खादामि।
अहं अहं रोटिकां सेवफलं खादामि व्यञ्जनम् अपि खादामि वदतु। अहं सेवफलं खादामि पुष्पान्नम् अपि खादामि। समीचीनम्। अहम् अन्नं खादामि रोटिका अपि खादामि। रोटिका अपि न रोटिकाम् अपि। अहम् अन्नं खादामि रोटिकाम् अपि खादामि। सम्यक्। भवन्तः अहम् किं किं क्रीडन्ति वदन्ति वा? अहं शाटिकां क्रीणामि, पुस्तकम् अपि क्रीणामि। अहं लेखनी क्रीणामि, पुस्तकम् अपि क्रीणामि। समीचीनम्। अहं पुस्तकं क्रीणामि। अहं अङ्कनी अपि क्रीणामि। अङ्कनीम् अपि क्रीणामि। सम्यक्। अहम् अहम् अहं वस्त्रं क्रीणामि पुष्पम् अपि क्रीणामि। समीचीनम्, उत्तमम्। अहं चषकं क्रीणामि द्रोणीमपि क्रीणामि। साधु। यदि अतिवृष्टिः भवति तर्हि जलमग्नः भवति। यदि तर्हि वयं गतदिने पठितवन्तः। यदि भूकम्पः भवति तर्हि किं किं भवति? गतदिने तत् पाठितमासीत्, किञ्चित् एकवारम् उक्त्वा एव अग्रे गच्छामि। यदि तर्हि यदि भूकम्पः भवति तर्हि किं किं भवति? तर्हि गृहस्य विनाशः भवति। यदि भूकम्पः भवति तर्हि प्राणनाशं भवति। प्राणनाशः भवति। यदि योगासनं करोति तर्हि किं किं भवति? तर्हि स्वास्थ्यं सम्यक् भवति। पूर्णं वाक्यं। यदि योगासनं करोति तर्हि स्वास्थ्यं सम्यक् भवति। यदि तर्हि गतदिने एतदपि पठितं। यथा तथा। ऐश्वर्या राय यथा अभिनयं करोति अहं तथा अभिनयं न करोमि। एषः कः? राजपालः। एकं वाक्यं वदति वा यथा तथा द्वारा? एतदपि गतदिने पाठितं। यथा तथा। यथा राजपालः कौतुकं करोति तथा अहं न करोमि। समीचीनम्। सचिनः यथा उत्तमं क्रीडति अहं तथा न क्रीडामि। एवं वाक्यानि कः पठति? शर्मिला महोदय, भवती पठति वा? नंबर 2। अमिताभवर्य यथा अभिनयति सः तथा न अभिनयति। अनन्तरं पुत्री यथा पठति पुत्रः तथा न पठति। सेवकः यथा कार्यं करोति अहं तथा न करोमि। अहं वदामि। अनन्तरं पठतु। प्रियंका सिंह महोदय।
श्रूयते? माता यथा पचति कर्मकारी तथा न पचति। कर्मकरी तथा न पचति। गुरु यथा पठयति शिष्य तथा न पठयति। टागरी महोदय, নম্বর 8 টা কি লেখা আছে? राकेशवर्यः राकेशवर्य यथा यानं चालयति अहं तथा न चालयामि। शरच्चन्द्रः शरच्चन्द्र यथा पुस्तकं लिखति अहं तथा न लिखामि। भवान् यथा संगणकं जानाति अहं तथा न जानामि। पञ्चवादनतः षड्वादनपर्यन्तं पठामि। अहं षड्वादनतः सप्तवादनपर्यन्तं योगासनं करोमि। ज्योति महोदय, सप्तवादनतः सपादसप्तवादनपर्यन्तं विश्रान्तिं स्वीकरोति। एवं वाक्यानि अग्रे वदन्ति वा? अहं सप्तवादनतः वादनतः अशुद्धं वादनतः अत्र पश्यतु, वादनतः, अत्र वादनं नास्ति। सप्तवादनतः अष्टवादनतः वादनपर्यन्तं पठामि। अत्र यत् लिखितमस्ति तदेव वदतु। 7:45 to 8 o'clock स्नामि। एतत् संस्कृतेन वदतु। अहं पादोन अष्टवादनतः अष्टवादनपर्यन्तं स्नामि। समीचीनम्। अनन्तरं रिंकु मंडल महोदय। महोदय, अहं 10वादनतः 4वादनपर्यन्तं विश्वविद्यालये भवामि। अनन्तरं अनुष्का सास्मल महोदय। आं महोदय, अहं 5वादनतः 6:30वादनपर्यन्तं संस्कृतं पठामि। समीचीनम्। अनिरुद्ध चक्रवर्ती महोदय। अहं 7वादनतः 9वादनपर्यन्तं अन्यविषयं पठामि। टागरी महोदय। अहं 9वादनतः 10वादनपर्यन्तं वादनतः मकारस्य लोपः वादनतः। अहं 9वादनतः 10वादनपर्यन्तं दूरदर्शनं पश्यामि। दूरदर्शनं दूरदर्शनं पश्यामि। अनन्तरम् अहं 10वादनतः 5वादन निद्रामि। सम्यक्। गणेशस्य प्रवासः। गणेशः जनवरी मासस्य 10मदिनाङ्कतः 11 दिनाङ्कपर्यन्तं
देहल्यां प्रवासं करोति। गणेशः 12 दिनाङ्कतः 13 दिनाङ्कपर्यन्तं मथुरायां प्रवासं करोति। कुत्र कुत्र प्रवासं करोति वदन्ति वा? गणेश 10 दिनक न पुनः अहम् एकवारं वदामि, शृण्वन्तु। गणेशः जनवरी मासस्य 10 दिनाङ्कतः 11 दिनाङ्कपर्यन्तं, तारीख डेट् दिनाङ्कः 10 दिनाङ्कतः 11 दिनाङ्कपर्यन्तं देहल्यां प्रवासं करोति। देहल्यां, नदी नद्याम्, आकारान्त शब्दः भवति चेत् मथुरायाम्, हस्तः हस्ते, भगवत्पुरं भगवत्पुरे, आग्रानगरम् आग्रानगरे, उज्जयिनी उज्जयिन्याम्। इदानीं वदन्ति वा? गणेशः गणेशः 14 दिनाङ्कतः कस्य मासस्य? जनवरी मासस्य। वदतु। गणेशः जनवरी मासस्य 14 दिनाङ्कतः 16 दिनाङ्कपर्यन्तं भारतपुरे प्रवासं करोति। अनन्तरं सुस्मिता करन् महोदय, भवती वदतु। गणेशः जनवरी मासस्य 17 दिनाङ्कतः 18 दिनाङ्कपर्यन्तम् आग्रा नगरम কি হবে ম্যাম ওটা? आग्रा नगरे प्रवासं करोति। देविका चटर्जी महोदय। गणेशः जनवरी मासस्य 19 दिनाङ्कतः 21 दिनाङ्कपर्यन्तं गङ्गापुरनगरे प्रवासं करोति। अहं वदामि। गणेशः जान्वरी मासस्य 12 दिनाङ्कतः 13 दिनाङ्कपर्यन्तं जयपुरं नगरे प्रवासं करोति। महोदय अहं वदामि वा? अवश्यं। शुभं महोदय वदतु। गणेशः जान्वरी मासस्य 24 दिनाङ्कतः 25 दिनाङ्कपर्यन्तं माधवपुरे प्रवासं करोति। साधु, उत्तमम्। अहं वदामि महोदय। अवश्यं वदतु। गणेशः जनवरी मासस्य 26 दिनाङ्कतः 27 दिनाङ्कपर्यन्तं इन्दोरनगरे प्रवासं करोति। उत्तमम्। अहं वदामि वा?
अवश्यं वदतु अनिरुद्ध महोदय। गणेशः जनवरी मासस्य अष्ट अष्टविंशति दिनाङ्कतः 29 दिनाङ्कपर्यन्तम् उज्जैन्यनगरे प्रवासं करोति। उज्जयिनी इति अस्ति दीर्घ अन्तिमे ई अस्ति चेत् यथा नदी नद्याम् उज्जयिनी उज्जयिन्याम् उज्जयिन्याम् स्पष्टम्? अहं वदामि वा? अवश्यं वदतु। गणेशः जनवरी मासस्य 30 दिनाङ्कतः 31 दिनाङ्कपर्यन्तं वडोदरायां प्रवासं करोति। सम्यक्। अहं गृहतः उपाहारगृहपर्यन्तं गच्छामि। अहम् उपाहारगृहतः आपणपर्यन्तं गच्छामि। देविका चटर्जी महोदय, अनन्तरं भवती कुतः कुत्र पर्यन्तं गच्छति वदति वा? आपणतः कार्यालये गच्छामि। अहम् आपणतः कार्यालये गच्छामि। कार्यालये गच्छामि न, कार्यालयपर्यन्तं कार्यालयपर्यन्तं गच्छामि। अनन्तरं प्रियङ्का सिंह महोदय, वदतु। अहं कार्यालयतः वाटिका पर्यन्तं गच्छामि। मध्ये एकं त्यक्तवती, कार्यालय अनन्तरं वित्तकोशः इति अस्ति। कार्यालयतः वित्तकोश, सरि। अहं कार्यालयतः वित्तकोशपर्यन्तः गच्छामि। पर्यन्तं गच्छामि, साधु। अनन्तरं कः वदति? अहं वदामि। अहं वित्तकोशतः वाटिकापर्यन्तं गच्छामि। उत्तमं। तुहिन् चक्रवर्ती महोदय। आं महोदय, अहं वाटिकातः देवालयः पर्यन्तं गच्छामि। प्रवरी महोदय। अहं देवालयतः शालापर्यन्तं पुनः वदतु। अहं देवालयतः न, अहं देवालयतः। अहं देवालयतः शालां पर्यन्तं गच्छामि। शालां पर्यन्तं न, शालापर्यन्तं। यदा तः पर्यन्तं भवति तत्र मन भवति, यथा गृहं तत्र गृहतः, उपाहारगृहम् उपाहारगृहतः, आपणः विसर्गः अत्र पुनः न भवति। आपणतः, कार्यालयतः कार्यालयपर्यन्तं, वित्तकोशतः वित्तकोशपर्यन्तं। अच्छा, अहं विद्यालयतः शालापर्यन्तं गच्छामि। इदानीं सुरेशः गच्छति। सुरेशः कुतः कुत्र पर्यन्तं गच्छति वदन्ति वा? इशिता मंडल महोदय। मैम वदतु। सुरेशः तः बेङ्गालुरु पर्यन्तं बेङ्गलुरुतः सुरेशः बेङ्गलुरुतः मदुरै पर्यन्तं मदुरु गच्छति।
गच्छति। अनन्तरं द्युतिदत्ता महोदये। सुरेशः बेङ्गलूरुतः मदुरै पर्यन्तं गच्छति। साधु। अनन्तरं द्युति महोदय। सुरेशः मदुरैतः रामेश्वरं पर्यन्तं गच्छति। पुनः एकवारं। सुरेशः मदुरैतः रामेश्वरं पर्यन्तं गच्छति। रामेश्वरं वदति वा? रामेश्वर मकार पुनः न भवति। रामेश्वर पर्यन्तं। रामेश्वर पर्यन्तं गच्छति। महोदय अहं वदामि वा? अवश्यम्। सुरेशः रामेश्वरतः कन्याकुमारी पर्यन्तं गच्छति। प्रियंका सिंह महोदय। अहं कन्याकुमारी तः तिरुवनन्तपुरं पर्यन्तं गच्छामि। सुरेशः शोना जाच्छे। सुरेशः तिरुवनन्तपुरतः अत्र पश्यतु, तिरुवनन्तपुरम् इति अस्ति। तिरुवनन्तपुरं वदतु। सुरेशः तिरुवनन्तपुरं तः আমি আবার সবাইকে বলছি, শেষে যে ময় হসন্ত আছে, শেষে যদি বিসর্গ থাকে, যদি নপুংসকলিঙ্গ শব্দ হয় তাহলে ময় হসন্ত থাকবে, যদি পুংলিঙ্গ শব্দ হয় তাহলে বিসর্গ থাকবে। যেমন রামেশ্বরম ময় হসন্ত আছে, তিরুবনন্তপুরম ময় হসন্ত আছে, এটা নপুংসকলিঙ্গ শব্দ, ফলম ব্যথা থাকলে যখন তহ পর্যন্ত আমরা যোগ করব, ওই মকারটাকে বাদ দিতে হবে। বাদ দিলে কি থাকে? তিরুবনন্তপুরম, রামেশ্বর, তারপর তহ করব, রামেশ্বর তহ, তিরুবনন্তপুর তহ অথবা তিরুবনন্তপুর পর্যন্তম। যদি বিসর্গ থাকে তাহলে সেই বিসর্গটা বাদ দিয়ে কি লিখবো? এখানে অকার হয়ে গেছে तिरुवनन्तपुरतः सुरेशः तिरुवनन्तपुरतः काल्टी पर्यन्तः गच्छामि। पर्यन्तं गच्छति। महोदय अहं वदामि। अवश्यम्। सुरेशः काल्टितः गोकर्ण पर्यन्तं गच्छामि। सम्यक्। महोदय अहं वदामि वा? सुरेशः गोकर्णतः शृङ्गेरी पर्यन्तं गच्छति। अहं वदामि। आं महोदय। सुरेशः शृङ्गेरीतः मैसूरपर्यन्तं गच्छति। अहम् अद्य आरभ्य योगासनं करोमि। भवन्तः कदा आरभ्य योगासनं करोति? प्रियंका सिंह महोदय, भवती कदा आरभ्य योगासनं करोति? अहम् अद्य आरभ्य योगासनं करोमि। अहम् आरभ्य अहं 6 वादने टाइम गीतां पठामि। अहं 6 वादने योगासन करोमि। षड्वादने। प्रश्नः कदा आरभ्य? अद्य आरभ्य, श्वः आरभ्य, परश्वः आरभ्य, आज থেকে, কাল থেকে, পরশু থেকে, आज কাল परशु।
अहम अहम श्वः आरभ्य अघ योगासनं यानी आज থেকে যদি হয় आरध्य अहम आरध्यतः योगासन करोमि। पुनः एकवारं वदति वा? अहम अद्यतः योगासन करोमि यानी आज अद्य থেকে आरभ्य आरभ्य अग्र अहम अग्र आरभ्य না বুঝতে পারছি না। আজকাল পরশু করানো হয়েছে হ্যাঁ অদ্য শ্বः হ্যাঁ হ্যাঁ আজকে থেকে অদ্য अहम परस्वः আচ্ছা যদি আমি বলি अहम परस्वः योगासन करोमि হবে না आरोग्य থেকে হবে বুঝতে পারছি না ভুলিয়ে যাচ্ছে। अहं पुनः वदामि হুম হুম। अहम् अद्य आरभ्य योगासनं करोमि। अहम् अद्य आरभ्य वेदमन्त्रं पठामि। भवती अद्य आरभ्य किं किं करोति वदति वा? मीन्स भवती आज महोदय अहं থেকে वदामि তাই তো अद्य आरभ्य किं करोति? आद्य आरभ्य गीतं पठामि समीचीनं अर्घ अर्ध आरभ्य संस्कृतं पठामि सम्यक् साधु। अनन्तरं सुस्मिता महोदय भवती अद्य आरभ्य किं करोति? अहम् अद्य आरभ्य गीतं गायामि। समीचीनम्। अन्य अद्य आरभ्य किं किं कुर्वन्ति वदन्तु। अहम् अद्य आरभ्य व्याकरणं पठामि। समीचीनम्। अहम् अद्य आरभ्य संस्कृतेन सम्भाषणं करोमि इति कः वदति? अहं वदामि संस्कृतेन सम्भाषणं करोमि अद्य आरभ्य। अहम् अद्य आरभ्य संस्कृतेन सम्भाषणं करोमि। उत्तमं बहु समीचीनम्। अद्य आरभ्य अद्य आरभ्य अद्य आरभ्य श्वः आरभ्य परश्वः आरभ्य ह्यः आरभ्य परह्यः आरभ्य एवं अद्य आरभ्य किं किं करोति श्वः आरभ्य किं किं करोति एवं वदन्ति वा? अहं श्वः आरभ्य शुकनाशोपदेश इति पुस्तकं पठिष्यामि। आरभ्य मानेटा कि এখন? আরম্ভ শুরু করা। अद्य আজকে আরভ্য আজ থেকে শুরু করে আজ থেকে এটা আমি রেগুলার করব। কাল থেকে আমি প্রতিদিন গীতা পড়ব। কাল থেকে আমি যোগাসন করব। পরশু দিন থেকে আমি এই কাজগুলো করব। अद्य आरभ्य আজকে থেকে श्वः आरभ्य आगामी काल থেকে परश्वः आरभ्य परशु থেকে वदन्ति वा इदानीं? ম্যাম মহোদয় अहं প্রতিদিন वदामि বলি কাল থেকে পড়বো কিন্তু পড়া আর হয় না। হ্যাঁ বললাম ম্যাম প্রতিদিনই বলি কাল থেকে পড়বো কিন্তু পড়া আর হয় না। तदर्थं वदतु अद्य आरभ्य करोमि। स्वः स्वः इति वदति चेत् न भवति। तर्हि अद्य एव करोतु। अहमि चिन्तयति मैम एवं হবে अहम संकल्पं स्वीकुर्वन्तु यद् न करोति तद् नूतनं किमपि अद्य आरभ्य वा श्वः आरभ्य करिष्यन्ति इति संकल्पं स्वीकुर्वन्तु। अहं चिन्तयति चिन्तयामि अहं चिन्तयामि स्वः आरभ्य स्वः आरभ्य स्वः आरभ्य
পশু থেকে শুরু করব। সহ আরিভতঃ পঠামি। श्वः आरभ्य তহ পঠামি মানে किं থেকে पठामि? যেহেতু वेदं पठामि। स्व वेदम्। आरभ्य अहं चिन्तयति अहं चिन्तयामि स्व आरभ्य वेदं पठामि। समीचीनम्। एवं प्रत्येके एकमेकं सङ्कल्पं स्वीकुर्वन्तु। लघु बृहत् सङ्कल्पं न स्वीकुर्वन्तु, तर्हि पालयितुं न शक्नुवन्ति। लघु सङ्कल्पं स्वीकुर्वन्तु, पालयन्तु। यथा अहं श्वः आरभ्य प्रतिदिनम् एकं संस्कृतश्लोकं पठामि। अहं श्वः आरभ्य प्रतिदिनं संस्कृतगीतं शृणोमि। চেষ্টাটা কি হবে? वदतु। চেষ্টা করাকে সংস্কৃতে কি বলবো? प्रयत्नं करोमि। चेष्टा करो, प्रयत्नं करोमि। अत्र सङ्कल्पं स्वीकरोतु। चेष्टा नाहं करिष्यामि, सङ्कल्पः। किं सर्वे महोदय कुर्वन्ति अहं वा? वदामि वा? संक्लामि। करोतु। अहम् एकं वदामि। अवश्यम्। अहं चिन्तयामि अद्य आरभ्य संस्कृतवाच्यपरिवर्तनम् अनुशीलं करोमि। संस्कृतवाच्यपरिवर्तनस्य अनुशीलनं करोमि। संस्कृतवाच्यपरिवर्तनम् अनुशीलं करोमि। वाच्यपरिवर्तनस्य संस्कृतवाच्यपरिवर्तनस्य अनुशीलनं करोमि। अभ्यासं करोमि। अस्तु, सम्यक्। एवम् अपरः कः सङ्कल्पं स्वीकर्तुम् इच्छति? करोतु। अहं श्वः आरभ्य परश्वपर्यन्तं किमपि न करोमि, केवलं विश्रामं करोमि। सम्यक्, उत्तमं सङ्कल्पं स्वीकरोति। पश्यतु। महोदय अहं वदामि वा? अहम् अद्य आरभ्य गीताश्लोकं पठामि। उत्तमम्, उत्तमं, सम्यक्। अन्ये न इच्छन्ति सङ्कल्पं स्वीकर्तुम्? अहं वदामि वा? रिङ्कु महोदय, अनन्तरम् अनिरुद्ध महोदय। अहं परश्वः आरभ्य अनुवादम् अभ्यासं करोमि। अनुवादस्य अभ्यासं करोमि। अनुवादस्य अभ्यासं करोमि। अद्य आरभ्य अपि न, श्वः अपि न, परश्वः। अस्तु, भवतु परश्वः आरभ्य। अनिरुद्ध महोदय। अहम् अद्य आरभ्य पालिव्याकरणम् अभ्यासं करोमि। व्याकरणं पठामि अथवा व्याकरणस्य अभ्यासं करोमि। व्याकरणं पठामि अथवा व्याकरणस्य अभ्यासं करोमि। अभ्यासं करोमि वदति चेत् व्याकरणस्य अभ्यासं करोमि। अच्छा। इतोपि कोऽपि वदति वा? अहं माता भिक्षुकस्य कृते भिक्षां ददाति। प्रधानमन्त्री महोदयः छात्रस्य कृते प्रमाणपत्रं ददाति। भिक्षुकः भिक्षुकस्य कृते, माता बालकस्य कृते औषधं ददाति। माता
कस्य कृते औषधं ददाति? बालकस्य कृते औषधं ददाति। माता बालकस्य कृते औषधं ददाति। माता बालकस्य कृते औषधं ददाति। सम्यक्। महिला महिला अस्ति, तरुणः अस्ति। महिला तरुणस्य कृते उपायनं ददाति। महिला कस्य कृते उपायनं ददाति? महिला तरुणस्य कृते उपायनं ददाति। छात्रः छात्रस्य कृते, छात्रः छात्रस्य कृते, कन्या कन्यायाः कृते, बालिका बालिकायाः कृते, भगिनी भगिन्याः कृते, मित्रं मित्रस्य कृते, बालकः बालकस्य कृते, छात्रः छात्रस्य कृते, गायकः गायकस्य कृते, सर्वे वदन्तु, केवलम् एकः द्वौ त्रयः एवं वदन्ति, सर्वे वदन्तु। अध्यापकः अध्यापकस्य कृते, छात्रः छात्रस्य छात्रस्य कृते, युवकः युवकस्य कृते, नायकः नायकस्य सेवकः सेवकस्य कृते, वैद्यः वैद्यस्य कृते, बालिका बालिकायाः बालिकायाः कृते, गायिका गायिकायाः कृते, नायिका नायिकायाः कृते सेविका सेविकायाः कृते, पाचिका पाचिकायाः कृते, जननी जनन्याः भगिनी भगिन्याः कृते, गृहिणी गृहिण्याः कृते, मित्रं मित्रस्य कृते, सः शिक्षकस्य कृते पुस्तकं ददाति। सः भिक्षुकस्य कृते धनं ददाति। अनन्तरं सः रमायाः कृते आभरणं ददाति। पाचिकायाः कृते, जनन्याः कृते, लतायाः कृते फलं ददाति। भगिन्याः कृते, लतायाः कृते फलं ददाति। कृते सः ददाति। चित्रं सः ददाति, सः शाटिकां ददाति। याः कृते तस्याः कृते शाटिकां ददाति। इदानीम् अनिरुद्ध महोदय, भवान् वदतु। लता लता गोपालस्य गोपालः मधुरः गोपालस्य कृते लता गोपालस्य कृते मधुरं ददाति। अनन्तरं वाक्यद्वयं वदतु। लता पुनः अहं शिक्षकस्य कृते ग्रन्थं ददामि। अनुष्का सास्मल महोदय आं महोदय। वदतु। लता ममतायाः टिप्पणीं ददाति। ममतायाः कृते टिप्पणीं ददाति। अहं
पुष्पायाः कृते धनं ददामि। अनन्तरं द्युति महोदय। लता भगिनी कृते लता भगिन्याः कृते सूचनां ददाति। अहं भगिन्याः कृते सूचनां ददामि। समीचीनम्। अनन्तरं देविका महोदय। लता श्रीमत्या कृते उपायनं ददाति। अहं मित्रस्य कृते सन्देशं ददामि। समीचीनम्। इशिता महोदय। हाँ मैम। वदतु। गुरुः गुरुः शिष्य कृते उपदेशं ददामि। पितामहं पौत्र कृते आशीषं पौत्रकृते न, पौत्रस्य कृते। यदा पौत्रस्य कृते इति आगच्छति ततः पूर्वं यः शब्दः अस्ति तत्र षष्ठी विभक्तिः। पौत्रस्य। पितामहः पौत्रस्य कृते आशीषं प्रददाति। धनिकः भिक्षुकस्य कृते भोजनं ददाति। छात्रा अध्यापकस्य कृते उपाहारं ददाति। अहमेकं वदामि। अवश्यं वद। जननी पुत्रस्य कृते अल्पाहारं ददाति। सैनिकाः देशस्य कृते युद्धं कुर्वन्ति। वयं समाजस्य कृते उत्तमं कार्यं कुर्मः। प्रियांका महोदय वदतु। शिशुः देवस्य कृते पुष्पं ददाति। अहं भगवनस्य कृते अत्र भवान् अस्ति तस्य षष्ठी विभक्ति। भवनस्य आपनात् भवतः भवतः अहं भवतः कृते चकलेहम् आनयामि। अहं भवन्तः कृते चॉकलेट नद्याः भवती गृहिण्याः जनन्याः अत्र समानरूपेण भवति भवत्याः। अहं भवत्याः कृते चक्लायम् आनयामि। आसन्दम् না আমি আগেরটাই রিপিট করলাম না। হ্যাঁ আমি আগেরটা আরেকবার বলে দিলাম। अहं तर्हि भवतः कृते अहं भवतः पुंलिंगे भवतः कृते भवान যদি থাকে भवतः আর যদি ভবতী থাকে তাহলে ভবত্যাহ। না আমি মানে ফার্স্টেরটাই দুবার বললাম সেটা। তারপরে স ভবত্যः कृते आसन्दम् आनयति। कृते इति योगः अस्ति चेत् षष्ठी विभक्ति भवति। कृते अव्यययोगेन षष्ठी विभक्तिः भवति। इदानीं कृते द्वारा वाक्यानि रचयन्ति वा? भवन्तः कस्य कस्य कृते किं किं यच्छन्ति, किं किम् आनयन्ति? अहं जनन्याः कृते शाटिकां क्रीणामि।
अहं छात्र कृते किं किं क्रीणन्ति? अहं छात्रः कृते पुस्तकं आनामि आनयामि। आनयामि छात्रस्य कृते। अहं छात्रस्य कृते पुस्तकम् आनयामि समीचीनम्। अन्ये वदन्तु। अहं वदामि वा? अहं पठनस्य कृते संस्कृतव्याकरणग्रन्थं क्रीणामि। अहं भ्रातस्य कृते वस्त्रं कस्य कृते? क्रीणामि। कृते? अहं भ्रातस्य न, भ्राता शब्द भ्रातुः कृते भवति। इदानीम् अत्र अनुज वदतु। अनुजस्य कृते। अनुज शब्दस्य अर्थः अपि भ्राता। अनुजस्य कृते। अहम् अनुजस्य कृते वस्त्रं क्रीणामि। अनन्तरम् अहं भगिन्याः कृते आपणतः मिष्टान्नम् आनयामि। कस्य कृते? भगिन्याः कृते। इतोपि? अहं गृहस्य कृते व्यजनानि क्रीणामि। उत्तमम्। शर्मिला महोदय। अपरः कोऽपि वदति चेत् वदतु। अहं महोदय, जनन्याः अहं वदामि वा महोदय? अवश्यम्। अहं जनन्याः कृते शाटिका क्रीणामि। शाटिकां क्रीणामि। शाटिकां क्रीणामि। बालकः विद्यालयं गच्छति। बालकः ह्यः विद्यालयं गतवान्। अतीतकाल अर्थे गतवान्। ह्यः विद्यालयं गतवान्। छात्रः पठति। छात्रः पठितवान्। बालकः क्रीडति। बालकः क्रीडितवान्। बालकः किं कृतवान्? क्रीडितवान्। तर्हि क्रीडति, क्रीडितवान्। गच्छति, गतवान्। पठति, पठितवान्। सर्वे अपि उच्चारणं कुर्वन्तु। इदानीमेव कण्ठस्थी कुर्मः वयं। पठति, पठितवान्। क्रीडति, क्रीडितवान्। पतितवान्। पठति इति वदामि। भवन्तः भारद्वयं पतितवान् पतितवान्, पतितवान् एवं भारद्वयं वदतु। पतति, पठितवान्। लिखति, लिखितवान् खादति, खादितवान् प्रेषयति, प्रेषितवान् आगच्छति, आगतवान् भारद्वयं वदन्तु। आगतवान्, आगतवान् प्रक्षालयति, प्रक्षालितवान् खादति, खादितवान् हसति, हसितवान् पठति, लिखितवान्। पठति, पठति, खादति, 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 खादितवान्, खादति, खादितवान्
इदानीं स्त्रीलिङ्गे गच्छति गतवती, पठति पठितवती पठितवती क्रीडति क्रीडितवती पठति पठितवती लिखति लिखितवती खादितवती खादितवती प्रेषयति प्रेषितवती आगच्छति आगतवती प्रक्षालयति प्रक्षालितवती मिलति मिलितवती गच्छति इति वदामि, भवन्तः आगतवती गतवती पुल्लिङ्गे स्त्रीलिङ्गे परिवर्तनं कुर्वन्तु। गच्छति गतवान् गतवान् गतवती पठति पठितवान् पठितवती क्रीडितवान् क्रीडितवती कृतवती देविका महोदय भवती वदतु। हसति हसितवान् हसितवती लिखति लिखितवान् लिखितवती गच्छति गतवान् गतवती हसति है पठति हसति हाँ हसति पठति पठति पठितवान् पठितवती हसति हसितवान् हसितवती सम्यक्। अनन्तरं द्युति महोदय भवती वदतु। खादति खादितवान् खादितवती क्रीडति क्रीडितवान् क्रीडितवती नयति नयितवान् नयितवती नयति नीतवान् नीतवती वदतु। नयति नीतवान् नीतवती सम्यक्। भवन्तः कुत्र कुत्र गतवन्तः कुत्र कुत्र गतवत्यः वदन्ति वा? भवान् कुत्र गतवान् भवती कुत्र गतवती? अहं कन्याकुमारीं न गतवती। अहं वाराणस्यां गतवती वाराणस्यां न वाराणसीं वाराणसीं गतवती सम्यक्। इतोपि अहं नैनीतालः गतवान् नैनीतालं गतवान् अहं पुरीं गतवती समीचीनम्। अहं दहल्लीं नगरे अहं दक्षिणेश्वरं गतवती सम्यक्। इदानीं किं किं पठितवान् किं पठितवती? अहं अहं रामायण पठितवती अहं रामायणं पठितवती अहं रामायणं पठितवती समीचीनं। टागरी महोदय अहं कथामृतं पठितवती समीचीनं। सुपाला अहं महोदय भरतसंहितं न पठितवान् तोहि चक्रवर्ती महोदय उत्तमं। सुपर्णा महोदय अहं लघुसिद्धान्तकौमुदीं पठितवती उत्तमम्। किं खादितवान् किं खादितवती वदन्ति वा? अहं रोटिका खादितवती अहं रोटिका खादितवती किं रोटिका अहं रोटिकां खादितवती
अहं मिष्टान्नं खादितवती। अनुष्का अहं महोदय वदतु। अहम् ओदनं खादितवती। किं किं दृष्टवान् किं किं दृष्टवती वदन्ति वा? दृष्टवान् दृष्टवती। अहं काञ्चनजङ्घा दृष्टवती। अहं गगनं दृष्टवती। अहं समुद्रं दृष्टवती। समीचीनम्। अहम् अयोध्यायां दृष्टवती। अयोध्यायां न अयोध्याम्। अयोध्यां दृष्टवती। अहं क्रीडास्थलं दृष्टवान्। किं दृष्टवान्? अहं क्रीडास्थलं दृष्टवान्। समीचीनम्। अहं कोलकातानगरं दृष्टवती। समीचीनम्। बालकः गतवान् बालकाः गतवन्तः। छात्रः पठितवान् छात्राः पठितवन्तः। सः लिखितवान् बहुवचने लिखितवन्तः। सः ते बहुवचने लिखितवन्तः। भवति। ते लिखितवन्तः। सः स्मृतवान् ताः सः न ते। ते स्मृतवन्तः। सः उक्तवान् ते उक्तवन्तः। सः दृष्टवान् ते दृष्टवन्तः। सः ज्ञातवान् ते ज्ञातवन्तः। बालकः आगतवान् बालकाः आगतवन्तः। शिक्षकः उपविष्टवान् शिक्षकाः उपविष्टवन्तः। कः आनीतवान् के आनीतवन्तः। सः ते कः के आनीतवन्तः। कः आनीतवान् के आनीतवन्तः। मैडम এই सः বক- दत्तवान् न श्रूयते महोदय। सः दत्तवान् ते दत्तवन्तः। ते दत्तवन्तः। सः आनीतवान् ते आनीतवन्तः। सः खादितवान् ते खादितवन्तः। ते खादितवन्तः। सा गतवती ताः गतवत्यः। सा स्मृतवती तो ते ताः तः स्मृतवत्यः। स्मृतवन्तः। यथा सः ते सा ताः। स्मृतवती स्मृतवत्यः। सा स्मृतवती परिवर्तनम् ताः ताः स्मृतवत्यः। सा हसितवती सा लिखितवती लिखितवत्यः। सा आनीतवती ताः आनीतवत्यः। सा पृष्टवती इष्टवत्यः जननी पीतवती जनन्याः जननी एकवचने बहुवचने जनन्यः। बालिका स्मृतवती बालिकायाः बालिकाः गायिका स्थापितवती गायिकाः स्थापितवत्यः। इष्टवती
सः सः इष्टवत्यः सः दृष्टवत् सः गतवान् ते गतवन्तः यदि एषः आगतवान् एते ते आगतवन्तः आगतवन्तः छात्रः लिखितवान् छात्राः छात्राः लिखितवन्तः लिखितवन्तः शिक्षिका पृष्टवती शिक्षिकाः शिक्षिकाः पृष्टवत्यः पृष्टवत्यः इदानीम् अनुष्का महोदय वदतु अग्रे सः पीतवान् आम् महोदय सः पीतवान् ते पीतवन्तः अनन्तरं वाक्यद्वयं वदतु अहम् आगतवान् वयम् आगतवन्तः वन्तः सम्यक् देविका महोदय अहं पीतवती वयं पीतवन्त्य अध्यापकः पठितवान् अध्यापकाः पठितवन्तः पाठितवन्तः सम्यक् तुहिन् चक्रवर्ती महोदय वदतु आम् महोदय जननी दत्तवती जनन्याः दत्यवत्यः सा नीतवती ताः नीतवत्यः उत्तमम् अनन्तरं शुभं राय महोदय वदतु हाँ महोदय अहं दृष्टवान् अहं दृष्टवान् सः दृष्टवन्तः अहं मिलितवान् सः मिलितवन्तः पुनः एकवारं वदतु अहं दृष्टवान् सः दृष्टवन्तः अहं वयम् अहं दृष्टवान् वयं अहं वयम् अहं दृष्टवान् वयं दृष्टवन्तः अहं मिलितवान् वयं मिलितवन्तः सम्यक् अनन्तरं शर्मिला घोष महोदय वदतु दुष्टः त्यक्तवान् दुष्टाः त्यक्तवन्तः प्राचार्य प्रेषितवान् प्राचार्याः प्रेषितवन्तः अनन्तरं सुस्मिता करण महोदय भगिनी दिष्टवती भगिन्याः दिष्टवन्तः दृष्टवत्यः अहं ज्ञानवान् वयं ज्ञातवान् अहं ज्ञातवान् वयं ज्ञातवन्तः प्रियंका सिंह महोदय भवती किं करोति इदानीम् इदानीं संस्कृतं कक्षायां पठामि व्यक्तिगतजीवने किं करोति अहं शिक्षिका अस्ति अहं शिक्षिका अस्मि प्रियंका सिंह महोदय शिक्षिका अस्ति पूर्वं छात्रा आसीत् प्रियंका सिंह महोदय
इदानीं शिक्षिका अस्ति पूर्वं छात्रा आसीत्। वृक्षः अस्ति अंकुरः आसीत्। মানে পাস্ট টেন্স করলে শুধু আসিত ম্যাম, মানে পাস্ট টেন্স করলে শুধু আসিতটা দিতে হবে, अस्तिটা আসিত है। इदानीं वृक्षः पूर्वम् अंकुरः आसीत्। इदानीं युवकः अस्ति पूर्वं बालकः आसीत्। वाक्यं रचयति वा? सः धनिकः अस्ति सः दरिद्रः आसीत्। एवं वाक्यम् अहं वदामि। अवश्यं वदतु। सः इदानीं धनिकः अस्ति पूर्वं दरिद्रः आसीत्। अनन्तरं विद्यालय सः विद्यालये आसीत्। আরেকটা কি হবে, এখন যেটা প্রেজেন্টলি যেটা হবে সেটা মানে কি বলবো, যে এখন মহাবিদ্যালয় सः विश्वविद्यालयः महाविद्यालयः। तर्हि पूर्वं महाविद्यालयः अनन्तरं विश्वविद्यालयः भवति। वदतु। आसीत् द्वारा वाक्यम्। विद्यालय आसीत्। तर्हि विश्वविद्यालयः अस्ति फुल सेंटेंस से बोलते हो? आसीत्। শুধু ওটাই? আচ্ছা আচ্ছা, আমি ভাবলাম সেন্টেন্স বানাতে হবে আর কিছু। विद्यालय अस्ति महाविद्यालय आसीत्। अनन्तरं सज्जनः अस्ति दुष्टः आसीत्। दुष्टः आसीत्। रामः सज्जनः अस्ति। रामः अस्ति आसीत्। वदन्तु। स्वामी अस्ति सेवकः आसीत्। रामः अध्यापकः अस्ति रामः छात्रः आसीत्। सा जननी अस्ति सा पुत्री आसीत्। लता वृद्धा अस्ति मण्डलम् सा आसीत् पूर्वं राज्यम् युवती अस्ति। आसीत्। अनन्तरं लता तरुणी अस्ति पूर्वं सा बाला आसीत्। इदानीं नगरम् अस्ति पूर्वं नदी आसीत्। अनन्तरं अधुना दूरवाणी व्यवस्था अस्ति पूर्वं पत्रव्यवस्था आसीत्। कः पुत्रः? महोदय, अहमेकं वाक्यं वदामि वा? सः जनकः अस्ति पूर्वं पुत्र आसीत्। आसीत्। पूर्वं शैत्यं न, इदानीं शैत्यम् अस्ति पूर्वम् उष्णता आसीत्।
वाक्यानि रचयन्ति वा? आसीत्। पूर्वं किं किम् आसीत्? पूर्वं किं किम् आसीत्? कोलकातायां पूर्वं किं किम् आसीत्? गृहे पूर्वं किं किम् आसीत् एवं वदन्ति वा? कलकत्ताया पूर्वे भिस्ती नामक जलपात्रमासीत्। पुनः एकवारं वदति वा कृपया? वदतु। कलकत्तायां पूर्वे भिस्ती नामक जलपात्रमासीत्। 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 अस्तु। अनन्तरं गृहे किं किम् अस्ति? किम् आसीत्? पूर्वे गुरु मम पूर्वे बालकः गुरुगृहे अस्ति। पूर्वं कथमस्ति? गुरुगृहे पूर्वं থাকতো अस्ति। সেটাই। पूर्वं छात्रः गुरुगृहे आसीत्। पूर्वे अस्ति। पूर्वं गुरुकुलम् आसीत्। छात्रः इदानीं गुरुगृहे विद्यालयः आसीत्। अस्ति। पूर्वं गुरुकुलम् आसीत्। इदानीं विद्यालयः अस्ति। विद्यालय आसीत्। पूर्वम् इदानीं। पूर्वम् इदानीं। दक्षिणेश्वरे पूर्वं पञ्चवटीवनम् आसीत्। इदानीं तत्र वनम् अस्ति वा? वनमस्ति इदानीं? न वनमस्ति। इदानीं वनं नास्ति। वटवृक्षाः सन्ति। वटवृक्षः किन्तु वनं नास्ति। किन्तु पूर्वं यदा श्रीरामकृष्णदेवः आसीत् तदा पञ्चवटी वनम् आसीत्। तत्र दिवाकाले अपि गन्तुं भयं प्राप्नोति स्म। कः भयं प्राप्नोति स्म? हृदय पूर्वः कल्पतरुवृक्षः आसीत्। इदानीं पूर्वं कल्पतरुवृक्षः आसीत्। इदानीं कल्पतरुवृक्षः नास्ति। वृक्षः नास्ति। सम्यक्। पूर्वम् इदानीम्। अधुना दूरवाणी अस्ति। पूर्वं तु दूरवाणी नासीत्। सम्यक्। पूर्वं दूरवाणी न आसीत्। अहं शिक्षिका अस्मि। अहं शिक्षिका अस्मि। पूर्वम् अहं छात्रा आसम्। अस्मि आसम्। अस्मि आसम्। अहं बालकः आसम्। अहं धीरः अस्मि। अहं चञ्चलः आसम्। अहम् अध्यापकः अस्मि। अहं छात्रः आसम्। पुंलिङ्गे। स्त्रीलिङ्गे अहम् अध्यापिका अस्मि। अहं छात्रा आसम्। एवं वाक्यानि रचयन्ति वा? अहं प्रधानमन्त्री अस्मि। अहं नेता आसम्। पुंलिङ्गे अस्ति तथापि वाक्यानि रचयन्ति।
अहं शिक्षकः अस्मि। अहं छात्रः आसम्। पूर्वम् अहं बुद्धिहीना आसम् इदानीं तु बुद्धिमती अस्मि। पुनः एकवारं वदतु। पूर्वम् अहं बुद्धिहीना आसम् इदानीम् अहं बुद्धिमती अस्मि। किञ्चित् उच्चैः वदति वा? न श्रूयते सम्यक्। पूर्वम् अहं बुद्धिहीना आसम् इदानीं तु बुद्धिमती अस्मि। अहम् बुद्धिहीना बुद्धिमती, अस्तु सम्यक्। अहम् इदानीं कोल्कतानगरे कोल्कतां गृहे अस्मि। अहं पूर्वे दिल्लीनगरं गृहे आसम्। आसम् आसम् अहं पूर्वे इदानीं अहं कोलकातार बाड़ीते, ताई तो? गृहे कोलकातां गृहे अस्मि। कोलकातायाः गृहे अस्मि। पूर्वं देहल्याः गृहे आसम्। दिहल्यः गृहे दिहल्यं हवन् दिहल्यः गृहे अहं गृहिण्याः अस्मि। पूर्वम् अहं वधू असम्। इदानीं किम् अस्ति? गृहिण्याः अस्मि। गृहिण्याः न गृहिणी, एकवचने गृहिणी। अहं गृहिणी अस्मि। पूर्वं वधूः आसम्। एवं वाक्यानि रचयन्ति वा? अस्मि आसम्, अस्मि आसम्। अहं पूर्वम् आसम्, अहम् इदानीम् अस्मि। अहं पूर्वं चञ्चला आसम्, इदानीम् अहं धीरा अस्मि। अहम् इदानीं विश्वविद्यालयस्य छात्राः अस्मि। पूर्वे अहं विद्यालयस्य छात्रा आसम्। सम्यक्। पूर्वे न पूर्वम् इति वदतु। पूर्वम्। पूर्वम् अहं पूर्वं संस्कृतं न पठति वदति न श्रूयते। अहं पूर्वं संस्कृतं न पूर्ति पाठं न पूर्वं সংস্কৃত। আপনি কি ছিলেন, কি এখন কি আছেন, সেটাই। আমি দিল্লিতে ছিলাম, এখন কলকাতায় আছি। আমি ছাত্র ছিলাম, শিক্ষিকা আছি। কি ছিলেন আর এখন কি আছেন। আমি কি করতাম সেটা নয়, কি ছিলেন আর এখন কি আছেন সেটা বলতে হবে। স্পষ্ট? अहं पूर्वे बाङ्ग्लाभाषस्य छात्री आसीत्। अहम् इदानीं अहं पूर्वम्, আমি আগে, পূর্বে না, পূর্বম ইতি বদন্তি। अहं पूर्वम्
पूर्वम् अहं पूर्वं बङ्गभाषायाः छात्रा आसम् अहम् इदानीम् এখন अहम् इदानीं संस्कृतभाषायाः छात्रा अस्मि पुनः वदतु एकवारम् अहम् अहं वङ्गभाषस्य छात्रः भाषस्य न आसीत् वङ्गभाषायाः वङ्गभाषायाः छात्रः आसीत् इदानीम् अहं संस्कृतभाषायाः छात्रः अस्मि सैनिकः आसीत् सैनिकाः आसन् एकवचने आसीत् बहुवचने आसन् सज्जनः आसीत् सज्जनाः आसन् उत्तमः आसीत् बहुवचने उत्तमाः आसन् उत्तमाः आसन् महापुरुषः आसीत् महापुरुषाः आसन् देवः आसीत् देवाः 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 आसन् आसन् सम्यक् इशिता महोदय अनन्तरं वदतु उत्तमः छात्रः उत्तमः छात्रः आसीत् बहुवचने उत्तमः छात्रः आसन् बहुवचने उत्तमः छात्रः छात्रः बहुवचनं किम् छात्रः छात्राः उत्तमः बहुवचनं किम् छात्रः छात्रः उत्तमः उत्तमः उत्तमाः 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 छात्राः आसन् वृक्षः आसीत् वृक्षाः आसन् पुनः वदतु वृक्षाः आसन् अनन्तरं वृक्षः आसीत् नेक्स्ट् परेट्ट फलम् आसीत् बहुवचनं फलं बहुवचनं किम् फलानि आसन् भवनं भवनानि आसन् বাক্যদ্বয় কেবলম একম না দুটো বাক্যই বলুন भवनम् आसीत् भवनानि आसन् मन्दिरम् आसीत् मन्दिराणि आसन् তারপর শর্মিলা ঘোষ মহোদয়ে जननी आसीत् जनन्याः आसन् निपुणः आसीत् निपुणाः आसन् आसन হ্যাঁ আসন উপরে লেখা আছে দেখুন आसन উচ্চারণটা ঠিক করে अपरा कोऽपि वदतु महोदय अहं वदति वा अवश्यं वदतु अध्यापिका आसीत् अध्यापिकाः आसन् प्राचार्या आसीत् प्राचार्याः आसन् अहं वदामि वदतु मित्रम् आसीत् मित्राणि आसन् सखी आसीत् सखियाः आसन् आङ्ग्लजनः इंग्रेज आङ्ग्लजनः आङ्ग्लजनः आसीत् आङ्ग्लजनाः आसन् आसन् सम्यक् अहं बालः आसम् वयं बालाः आस्म
अहम आसम, अहम आसम, वयम आस्म, अहम आसम, वयम आस्म, सः आसीत्, ते आसन्, अहम आसम, अहम आसम, वयम आस्म। एकः स्यूतः, एकः स्यूतः, एकः कूर्मः कच्छपः, कूर्मः, एकः व्याघ्रः व्याघ्रः, व्याघ्रः अनन्तरं एकः दण्डः एकः दण्डः एकः मृगः एकः मृगः एका नौका नौका, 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 एका नौका, नौका एका लेखनी, एका लेखनी एका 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 बालिका बालिका एका कूपी एका कूपी एका एका शिक्षिका अनन्तरं एका घटी एका घटी पुष्पम्, एकं पुष्पम् तं पुष्पम् एकं सेवफलम् एकं सेवफलम् सेवफलम्, एकं एकं रेलयानम् रेलयानम् एकं लोकयानम् एकं लोकयानम् एकम् एकं उरुसङ्गणकम् सङ्गणकम् एकम् उरुसङ्गणकम् एकं मोदकम् एकं लाडुकम् एकं मोदकम् एकं मोदकम्, एकं लड्डुकम्, एकः चषकः, एका माला, एका लेखनी, एकं पुस्तकम्, एकः, एका, एकं वदन्ति वा मया सह? वदन्तु। एकः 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 चषकः एका माला, का माला अहं यद् वदामि तदेव एका लेखनी वदतु। एकः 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 चषकः पुस्तकम् উচ্চারণ করো, আমি যেটা বলছি সেটাই উচ্চারণ করুন। एकः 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 एका एका एकम् एकम् एकः एका एकं वदन्तु। एकः एकम् इदानीम् अत्र योजयन्तु। एकः एका एकम्। ईशिता महोदय वदतु। एकः चमसः एकः दूरवाणी না না নাম্বার 2 1 2 পাশাপাশি আছে দেখুন। ও एकः कुञ्चिका एकः दूरवाणी কুঞ্চিকা কি হবে? एकम एका হবে কুঞ্চিকা শেষে কি আছে? একা কুঞ্চিকা। दूरवाणी एकः दूरवाणी না एकम पुष्प एकः अह चमसः কুঞ্চিকা एका কুঞ্চিকা দীর্ঘ ই থাকলেও স্ত্রীলিঙ্গ। একা দূরবাণী যেমন করে সা
सा कुञ्चिका, सा दूरवाणी, एषा दूरवाणी, एषा कुञ्चिका। एतद् वयं पूर्वं पठितवन्तः। एकं पुष्पं। कुञ्चिका, दूरवाणी सবই নপুংসকলিঙ্গ, সবই ক্লিবলিঙ্গ, তা কিন্তু নয় সংস্কৃতে। শব্দ অনুযায়ী পুংলিঙ্গ স্ত্রীলিঙ্গ নির্ণীত হবে। জড়বস্তু মানেই নপুংসকলিঙ্গ, তা কিন্তু নয়। তাহলে দূরবাণী एका দূরবাণী एका दूरवाणी पुष्पम एकं पुष्पं पुस्तकम एकं খুব সহজ উপায়। একাহ শেষে বিসর্গ আছে, একই রকম উচ্চারণ যখন হবে তখন একাহ। আর নপুংসকলিঙ্গ শেষে ম থাকলে একম। পুষ্পম, ফলম, গৃহম, পত্রম, পর্ণম, মন্দিরম সব একম। এবার স্ত্রীলিঙ্গের ক্ষেত্রে আকার আর ইকার। কুঞ্চিকা, दूरवाणी, जननी। हाँ, एकम पुष्पम। हस्तः एकः लेखनी। एका एका लेखनी पात्रम एकं पात्रं मार्गः पुस्तकम् एकः एकः मार्गः एका नासिका एका नासिका वृक्षः एकः वृक्षः एकः एकः दर्पणः एकः दर्पणः दूरदर्शनम् दर्पणः एकः हस्तः कूपी एका कूपी एकं दूरदर्शनम् एकः स्यूतः एकः सूतः स्यूतः एकम् उपनिषदम् एकं उपनेत्रम् एका पत्रिका एका पत्रिका पत्रिका घटः एकः एकः घटः एकः घटः एकः एका एकम्। अहं गृहकार्यं PDF रूपेण प्रेषयामि, तद् गृहे कुर्वन्तु। अस्तु, शान्तिमन्त्रेण वयं समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। शुभरात्रिः, पुनर्मिलामः। शुभरात्रि। शुभरात्रिः। शुभरात्रिः।